श्रीब्रह्मणा कृतं विष्णुस्तोत्रम् क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं
यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं
ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामर्वपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामर्वपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामर्वपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामर्वपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तो अस्यखिलात्मकः व्यापी सर्वामर्वपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत ववन्दे चरणो मूर्धा
कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तोऽस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः त्वमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तोऽस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः त्वमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तोऽस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः त्वमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तोऽस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः त्वमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच त्वं गतिः सर्वभूतानां नन्तोऽस्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः त्वमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हष्यन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः। क्षीरोदस्योत्तरं कूलं यत्रास्ते हरिरीश्वरः दृष्ट्वा देवं जगद्योनिं विष्णुं विश्वगुरुं शिवं ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ववन्दे चरणो मूर्धा कृताञ्जलिर्भाषत। ब्रह्मोवाच
त्वं गतिः सर्वभूतानां नन्तो अश्यखिलात्मकः व्यापी सर्वामरवपुर्महायोगी सनातनः तौमात्मा सर्वभूतानां प्रधानं प्रकृतिः परा वैराग्यैश्वर्यनिरतो वागतीतो निरञ्जनः त्वं कर्ता चैव भर्ता च विहन्ता सुरविदिशां त्रातुमर्हस्य नन्तेषु त्रातासि परमेश्वरः इत्थं च विष्णुर्भगवान् ब्रह्मणा सम्प्रबोधितः इति श्री कूर्मपुराणे पूर्वभागे षोडशाध्यायान्तर्गतं ब्रह्मकृतं विष्णुस्तोत्रं श्रीनारायणार्पणमस्तु। ओं श्रीनारायणाय नमः।